मरी जिद्द मनो मरी जिद्द मनो हंस हंस सुपर्णो सुपर्णो भुजगोत्तमः भुजगोत्तमः हिरण्यनाभ हिरण्यनाभ सुतपाः सुतपाः पद्मनाभः पद्मनाभः प्रजापतिः प्रजापतिः मरीचिद्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्यु अमृत्यु सर्वदृक्सिंहा सर्वदृक्सिंहा संधाता संधाता संधिमान स्थिरः संधिमान स्थिरः अजो अजो दुर्मर्षणा दुर्मर्षणा सास्ता सास्ता विश्रुतात्मा विश्रुतात्मा सुरारिह सुरारिह अमृत्यु सर्वदृक्सिंहः संधाता संधिमान स्थिरः अजो दुर्मर्षणः सास्था विश्रुतात्मा सुरारिह गुरुर्गुरुतमो गुरुर्गुरुतमो धाम धाम सत्यसत्य सत्यसत्य पराक्रमः पराक्रमः निमिषो निमिषो निमिषस्रग्वी निमिषस्रग्वी वाचस्पति वाचस्पति रुदारधीः रुदारधीः गुरुर्गुरुतमो धाम सत्यसत्य पराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणिर्ग्रामणीः अग्रणिर्ग्रामणीः श्रीमान् न्यायो श्रीमान् न्यायो नेता नेता समीरणः समीरणः सहस्रमूर्धा सहस्रमूर्धा विश्वात्मा विश्वात्मा सहस्राक्ष सहस्राक्ष सहस्रपात् सहस्रपात् अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो आवर्तनो निवृत्तात्मा निवृत्तात्मा संवृत संवृत संप्रमर्धनः संप्रमर्धनः अहसंवर्तको वह्निर् अनिलो अनिलो धरणीधरः धरणीधरः आवर्तनो निवृत्तात्मा संवृतः संप्रमर्धनः अहसंवर्तको वह्निरनिलो धरणीधरः सुप्रसादः सुप्रसादः प्रसन्नात्मा प्रसन्नात्मा विश्वसृड्विश्व विश्वसृड्विश्व भुग्विभुः भुग्विभुः सत्कर्ता सत्कर्ता सत्कृतः साधु सत्कृतः साधु जह्नुर्नारायणो जह्नुर्नारायणो नरः नरः सुप्रसादः प्रसन्नात्मा विश्वसृड्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो असंख्येयो प्रमेयात्मा प्रमेयात्मा विशिष्ट विशिष्ट शिष्टकृच्छुचिः शिष्टकृच्छुचिः सिद्धार्थ सिद्धार्थ सिद्धसंकल्प सिद्धसंकल्प सिद्धिद सिद्धिद सिद्धिसाधनः सिद्धिसाधनः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थ सिद्धसंकल्प सिद्धिद सिद्धिसाधनः
वृषाही वृषाही वृषभो वृषभो विष्णुर विष्णुर वृषपर्वा वृषपर्वा वृषोदरः वृषोदरः वर्धनो वर्धनो वर्धमानश्च वर्धमानश्च विविक्तः विविक्तः श्रुतिसागरः श्रुतिसागरः वृषाही वृषभो विष्णुर वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो सुभुजो दुर्धरो दुर्धरो वाग्मी वाग्मी महेन्द्रो महेन्द्रो वसुदो वसुः वसुदो वसुः नैकरूपो नैकरूपो बृहद्रूपः बृहद्रूपः सिपिविष्टः सिपिविष्टः प्रकाशनः प्रकाशनः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः सिपिविष्टः प्रकाशनः ओजस्तेजो ओजस्तेजो द्युतिधरः द्युतिधरः प्रकाशात्मा प्रकाशात्मा प्रतापनः प्रतापनः बुद्धस्पष्टाक्षरो बुद्धस्पष्टाक्षरो मन्त्र मन्त्र चन्द्रांशुर् चन्द्रांशुर् भास्करद्युतिः भास्करद्युतिः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः बुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशूद्भवो अमृतांशूद्भवो भानुः भानुः शशिबिन्दु शशिबिन्दु सुरेश्वरः सुरेश्वरः औषधम् औषधम् जगत्सेतु जगत्सेतु सत्यधर्मा सत्यधर्मा पराक्रमः पराक्रमः अमृतांशूद्भवो भानुः शशिबिन्दुः सुरेश्वरः औषधम् जगतस्येतु सत्यधर्म पराक्रमः भूतभव्य भूतभव्य भवन्नाथः भवन्नाथः पवनः पवनः पावनो नलः पावनो नलः कामः कामः कामकृत्कान्तः कामकृत्कान्तः कामः कामः कामप्रदः प्रभुः कामप्रदः प्रभुः भूतभव्य भवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादि युगादि कृद्युगावर्तो कृद्युगावर्तो नैकमायो नैकमायो महाशनः महाशनः अदृश्यो अदृश्यो व्यक्तरूपस्य व्यक्तरूपस्य सहस्रजित् सहस्रजित् अनन्तजित् अनन्तजित् युगादि कृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो इष्टो विशिष्ट विशिष्ट शिष्टेष्टः शिष्टेष्टः शिखण्डी शिखण्डी नहुषो वृषः नहुषो वृषः क्रोधः क्रोधः क्रोधकृत्कर्ता क्रोधकृत्कर्ता विश्वबाहुर् विश्वबाहुर् महीधरः महीधरः इष्टो विशिष्ट शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः अच्युतः प्रतितः प्राणः प्रतितः प्राणः प्राणदो प्राणदो वासवानुजः वासवानुजः अपां निधि अपां निधि अधिष्ठान अधिष्ठान
अप्रमत्तः अप्रमत्तः प्रतिष्ठितः प्रतिष्ठितः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दः स्कन्दधरो स्कन्दधरो धुर्यो धुर्यो वरदो वरदो वायुवाहनः वायुवाहनः वासुदेवो वासुदेवो बृहद्भानुर् बृहद्भानुर् आदिदेवः आदिदेवः पुरन्दरः पुरन्दरः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोक अशोक स्तारणस्तारः स्तारणस्तारः सूरसौरी सूरसौरी जनेश्वरः जनेश्वरः अनुकूल अनुकूल सतावर्तः सतावर्तः पद्मी पद्मी पद्मनिभेक्षणः पद्मनिभेक्षणः अशोकस्तारणस्तारः सूरसौरिर्जनेश्वरः अनुकूलसतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोर् पद्मनाभो रविन्दाक्षः रविन्दाक्षः पद्मगर्भ पद्मगर्भ शरीरभृत् शरीरभृत् महर्दिरुद्धो महर्दिरुद्धो रुद्धात्मा रुद्धात्मा महाक्षो महाक्षो गरुडध्वजः गरुडध्वजः पद्मनाभो रविन्दाक्षः पद्मगर्भशरीरभृत् महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुल अतुल शरभो भीम शरभो भीम समयज्ञो समयज्ञो हविर्हरिः हविर्हरिः सर्वलक्षण सर्वलक्षण लक्षण्यो लक्षण्यो लक्ष्मीवान् लक्ष्मीवान् समितिं जयः समितिं जयः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिं जयः विक्षरो विक्षरो रोहितो मार्गो रोहितो मार्गो हेतुर्दामोदरस्सह हेतुर्दामोदरस्सह महीधरो महीधरो महाभागो महाभागो वेगवानमिताशनः वेगवानमिताशनः विक्षरो रोहितो मार्गो हेतुर्दामो दरस्सह महीधरो महाभागो वेगवानमिताशनः।